ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वात्रिंशं दशकं मत्स्यावतारवर्णनं। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोद्यतकाण्डकल्पे निद्रोन्मुख ब्रह्ममुखात् हृतेषु वेदेष्वदित्सः किल मत्स्यरूपम्। सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिता आकृतिः त्वमदृश्यताः कश्चन बालमीनः। क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं। योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः। प्राप्ते त्वदुक्तेह निवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धम् अपारवारिणी उद्गूर्णमानः शरणं ययौ त्वाम्। धरां त्वद् आदेशकरीमवाप्तं नौरूपिणीम् आरुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वम् अम्बुदे आविर्भूः महीयान्। जशाकृतिं योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः। आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः। कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्ताप्य सत्यव्रतभूमिपं तं वैवस्वताख्यं मनुमादधानः क्रोधाद् हयग्रीवम् अभिद्रुतो भूः। स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जन आगारपते प्रपायाः। ॐ तत्सत् इति श्रीमन्नारायणीये द्वात्रिंशं दशकं समाप्तं। श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।